श्री मूगाम्बिका पंजरत्नस्तोत्र। ॐ मूलाम्बोरुहमध्यकोणविलसत् बन्धुकराद्गोज्ज्वलां ज्वालाजालजितेन्दुकान्तिलहरीम् आनन्दसन्दायिनीं हेलालालितनीलकुन्दलधरां नीलोत्पलीयां शुकां कोल्लूराद्रिनिवासिनीं भगवतीं ध्यायामि मूगाम्बिकां। बालादित्यनिभाननां त्रिनयनां भालेन्दुना भूषितां नीलाकारसुकेशिनीं सुललितां नित्यानदानप्रदां शङ्खं चक्रगदाभयं च ददतीं सारस्वतार्थप्रदां तां बालां त्रिपुरां शिवेन सहितां ध्यायामि मूगाम्बिकां। मध्याह्नार्कसहस्रकोटिसदृशां मायान्तकारस्थितां मायाजालविराजितां मदगरीं मारेण संसेवितां शूलं पाशकपालपुस्तकधरां शुद्धार्थविज्ञानदां तां बालां त्रिपुरां शिवेन सहितां ध्यायामि मूगाम्बिकां। कल्याणीं कमलेक्षणां वरनिधिं मन्दारचिन्तामणिं कल्याणीं कनसंस्थितां कनकृपां मायां महावैष्णवीं कल्याणीं भगवतीं विकर्मशमनां काञ्चीपुरीं कामदां कल्याणीं त्रिपुरां शिवेन सहितां ध्यायामि मूगाम्बिकां। कालाम्बोदरकुन्दलां स्मितमुखीं कर्पूरहारोज्ज्वलां कर्णालम्बितहेमकुण्डलधरां माणिक्यकाञ्चीधरां कैवल्यैकपरायणां कलमुखीं पद्मासने संस्थितां तां बालां त्रिपुरां शिवेन सहितां ध्यायामि मूगाम्बिकां। मन्दारकुन्दकुमुदोत्पलमल्लिकाब्जै शृङ्गारवेशसुरपूजितवन्दिताङ्ग्रे मन्दारकुन्दकुमुदोत्पलसुन्दराङ्गी मूगाम्बिके मयि निदेहि कृपाकटाक्षम्।